श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं षडुत्तर शततमः सर्गः। सारथिः सरथं हृष्टः परसैन्य प्रदर्शनं गन्धर्वनगराकारं समुच्छ्रित पताकिनं युक्तं परमसम्पन्नैः वाजिभिः हेममालिभिः युद्धोपकरणैः पूर्णं पताकाध्वजमालिनं प्रसन्तमिव चाकाशम् ग्रसन्तमिवश्चाकाशं नादयन्तं वसुन्धरां प्रणाशं परसैन्यानां स्वसैन्यस्य प्रहर्षनं रावणस्य रथं क्षिप्रं चोदयामास सारथिः तमापतन्तं सहसा स्वनवन्तं महाध्वजं रथं राक्षसराजस्य नरराजोददर्शः कृष्णवाजिसमायुक्तं युक्तं रौद्रेण वर्चसा दीप्तमानमिका मिवाकाशे विमानं सूर्यवर्चसं तटित्पताकगहनं दर्शितेन्द्रायुधप्रभं शरदारा विमुञ्चन्तं धाराधरमिवाम्बुदं सदृष्ट्वा मेघसङ्काशमापतन्तं रथं रिपोः विज्राभिमृष्टस्य धीयतः सदृशस्वनं विस्फारयन् वै वेगेन बालचन्द्राननं धनुः उवाच मातलिं रामः सहस्राक्षस्य सारथिं मातले पश्य संरब्धम् आपतन्तं रथं रिपोः यथा पसव्यं पतता वेगेन महता पुनः समरे हन्तुमात्मानं तथा तेन कृता मतिः तदप्रमादमातिष्ठं प्रत्युत् गच्छ रथं रिपोः विध्वंस सहितुमिच्छामि वायुर्मेघमिवोत्थितम् अविक्लवससम्भ्रान्तम् अव्यग्रगृहे हृदये क्षणं रश्मिसञ्चारनियतं प्रचोदय रथं द्रुतं कामं न त्वं समाधेय पुरन्दर रथोचितः युयुत्सुरहमेकाग्रः समारये त्वां न शिक्षये परितुष्टः रामस्य तेन वाक्येन मातली प्रचोदयामास रथं सुरसारथिरुत्तमः अपसव्यं ततः कुर्वन् रावणस्य महारथं चक्रे सम्भूतरजसा रावणं व्यवधूनयत् ततः क्रुद्धो दशग्रीवस्ताम्रविस्फारितेक्षण रथप्रतिमुखं रामं सायकैरवधूनयत् दर्शनामर्शितो रामो धैर्यं रोषेण लम्भयन् जग्राह सुमहावेगं मैन्द्रं युधिशरासनं शरांश सुमहावेगान् सूर्यरश्मि समप्रभान् तदुपोडं महद्युद्धं अन्योन्य अवकाङ्क्षिणोः परस्पराभिमुखयो दृप्तयोरिव सिंहयोः ततो देवा स गन्धर्वा सिद्धार्ष परमर्षय समीयुर्द्वैरथं द्रष्टुं रावणक्षयकाङ्क्षिणः समुत्पेतुरथोत्पाता दारुणा रोमहर्षणाः रावणस्य विनाशाय राघवस्योदयाय च ववर्ष रुधिरं देवो रावणस्य रथोपरि वातामण्डलि स्त्री तीव्रा व्यपसव्यं प्रचक्रमुः महद्गृद्रकुलं चास्य भ्रममाणं नभस्थले येन येन रथो याति तेन तेन प्रधावति सन्ध्या चावृता लंका जपा पुष्प निकाशया दृश्यते संप्रदीप्तेन दिवसेपि वसुन्धरा सनिर्घात
महोल्काश्च संप्रपेतुर्महात्स्वनाः विषादयंस्ते रक्षांसि रावणस्य तदाहिताः रावणशयतस्तत्र प्रचचालस्वसुन्दरा रक्षसां च प्रहरतां गृहीता इव बाहवा ताम्राः पीताः सीता श्वेता पतिता सूर्य रश्मया दृश्यन्ते रावणस्याग्रे पर्वतस्येव धातवः गृध्रैरनुगताश्चास्य वसन् वमन्तो ज्वलनं मुखैः प्रणेधुर्मुखमीक्षन्त्यः संरब्धमशिवं शिवाः प्रतिकूलं ववौ वायु रणे प्रांशून् समुत्किरन् तस्य राक्षसराजस्य कुर्वन् दृष्टिविलोपनम् निपेतुरिन्द्र इन्द्राशनयः सैन्ये चास्य समन्तत दुर्विषह्यस्वरो ह्यस्वराघोरं विना जलधरोदयं दिशश्च प्रतिशः सर्वा बभूवुस्तिमिरावृताः पांसु वर्षेण महता दुर्दर्शं च नभोऽभवत् कुर्वत्यः कलहं घोरं सारिकास्तद्रथं प्रति निपेतु शतशस्तत्र दारुणा दारुणारुताः जगनेभ्यः स्फुलिकाङ्गश्च नेत्रेभ्यो श्रूणि सन्ततं मुमुचुस्तस्य तु गगास्तुल्यमग्निं च वारि च एवं प्रकारा बहवः समुत्पाता भयावहाः रावणस्य विनाशाय दारुणा जग्निरे रामस्यापि निमित्तानि सौम्यानि च शिवानि च बभूवुर्जयशंसीनि प्रादुर्भूतानि सर्वशः निमित्तानि ह सौम्यानि राघवस्य जयाय च वै दृष्ट्वा परमसङ्घृष्टो हतं मेने च रावणम् ततो निरीक्ष्यात्मगतानि राघवो रणे निमित्तानि निमित्तकोविदः जगामै हर्षै च परां च निवृत्तिं चकारयुद्धे ह्यधिकं च विक्रमम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे षडुत्तरशततमः सर्गः।